श्रीगणेशाय नमः। ॐ श्री सरस्वत्यै नमः। श्रीरेणुकास्तोत्रम्। ऐन्द्रियादिवन्दितपते वरदेभीष्टकामदे कामदेवरचितेनन्ते रेणुके अम्ब नमोऽस्तु ते। एकवीरे निजाधारे रुचिरे सज्जनादरे उदरे रेणुसञ्जाते रेणुके अम्ब नमोऽस्तु ते। करुणारससम्पूर्णे नयने सुस्मितानने शोभने पाहि नो भीते रेणुके अम्ब नमोऽस्तु ते। वीरमातर्महादेवी त्वदन्या का परा भुवि तारिणी दुर्गतोऽनन्ते रेणुके अम्ब नमोऽस्तु ते। राममातर्महामाये जमदग्नि प्रिया भये विजये वेदनुते रेणु के अम्ब नमोऽस्तु ते। यैरचिते तव पदे ते धन्या परमे पदे निहितास्ते सुरनुते रेणुके अम्ब नमोऽस्तु ते। न त्वदन्या गतिर्देवी परमा खलु साम्भवी भुक्तिमुक्तिप्रदेशान्ते रेणुके अम्ब नमोऽस्तु ते। यः केशवेश्वरश्चापि सृष्टिस्त्यन्तकारिणः प्रसादादेव तेनन्ते रेणुके अम्ब नमोऽस्तु ते। जगदम्बे नमोऽस्तु रेणुके परिपाहीश्वरी नः सुभावुके जय लाभयशप्रदे मुदे स्तुति रेसास्तु तवाखिलार्थदे। नावाहनं नार्चनपद्धतिं ते जाने न भक्तिं त्वयमे भवान्तके अथापि मां त्वं कुलदेवी भक्तं कुलोद्भवं पाहयपि चार्थसक्तम्। मातापुरनिवासिन्या श्रीदेव्याः स्तोत्रमुत्तमम् यः पठेत् प्रियतो भक्त्या सर्वान् कामान् स आप्नुयात्। ऐन्द्रियादिवन्दितपते वरदेभीष्टकामदे कामदेवरचितेनन्ते रेणुके अम्ब नमोऽस्तु ते। एकवीरे निजाधारे रुचिरे सज्जनादरे उदरे रेणुसञ्जाते रेणुके अम्ब नमोऽस्तु ते। करुणारससम्पूर्णे नयने सुस्मितानने शोभने पाहि नो भीते रेणुके अम्ब नमोऽस्तु ते। वीरमातर्महादेवी त्वदन्या का परा भुवि तारिणी दुर्गतोऽनन्ते रेणुके अम्ब नमोऽस्तु ते। राममातर्महामाये जमदग्नि प्रिया भये विजये वेदनुते रेणु के अम्ब नमोऽस्तु ते। यैरचिते तव पदे ते धन्या परमे पदे। निहितास्ते सुरनुते रेणुके अम्ब नमोऽस्तु ते। न त्वदन्या गतिर्देवी परमा खलु शाम्भवी भुक्तिमुक्तिप्रदेशान्ते रेणुके अम्ब नमोऽस्तु ते। यः केशवेश्वरश्चापि सृष्टिस्त्यन्तकारिणः प्रसादादेव तेनन्ते रेणुके अम्ब नमोऽस्तु ते। जगदम्बे नमोऽस्तु रेणुके परिपाहीश्वरी नः सुभावुके। जय लाभयश प्रदे मुदे स्तुति रेसास्तु तवाखिलार्थदे। नावाहनं नार्चनपद्धतिं ते जाने न भक्तिं त्वयमे भवान्तके। अथापि मां त्वं कुलदेवी भक्तं कुलोद्भवं पाहयपि चार्थसक्तम्। मातापुरनिवासिन्या श्रीदेव्याः स्तोत्रमुत्तमम् यः पठेत् प्रियतो भक्त्या सर्वान् कामान् स आप्नुयात्। ऐन्द्रियादिवन्दितपते वरदेभीष्टकामदे कामदेवरचितेनन्ते रेणुके अम्ब नमोऽस्तु ते। एकवीरे निजाधारे रुचिरे सज्जनादरे उदरे रेणुसञ्जाते रेणुके अम्ब नमोऽस्तु ते। करुणारससम्पूर्णे नयने सुस्मितानने शोभने पाहि नो भीते रेणुके अम्ब नमोऽस्तु ते। वीरमातर्महादेवी त्वदन्या का परा भुवि तारिणी दुर्गतोऽनन्ते रेणुके अम्ब नमोऽस्तु ते। राममातर्महामाये जमदग्नि प्रिया भये विजये वेदनुते रेणु के अम्ब नमोऽस्तु ते। यैरचिते तव पदे ते धन्या परमे पदे निहितास्ते सुरनुते रेणुके अम्ब नमोऽस्तु ते। न त्वदन्या गतिर्देवी परमा खलु शाम्भवी भुक्तिमुक्तिप्रदेशान्ते रेणुके अम्ब नमोऽस्तु ते। यः केशवेश्वरश्चापि सृष्टिस्त्यन्तकारिणः प्रसादादेव तेनन्ते रेणुके अम्ब नमोऽस्तु ते। जगदम्बे नमोऽस्तु रेणुके परिपाहीश्वरी नः सुभावुके। जय लाभयश प्रदे मुदे स्तुति रेसास्तु तवाखिलार्थदे। नावाहनं नार्चनपद्धतिं ते जाने न भक्तिं त्वयमे भवान्तके। अथापि मां त्वं कुलदेवी भक्तं कुलोद्भवं पाहयपि चार्थसक्तम्। मातापुरनिवासिन्या श्रीदेव्याः स्तोत्रमुत्तमम् यः पठेत् प्रियतो भक्त्या सर्वान् कामान् स आप्नुयात्। ऐन्द्रियादिवन्दितपते वरदेऽभीष्टकामदे। कामदेवरचितेनन्ते रेणुके अम्ब नमोऽस्तु ते। एकवीरे निजाधारे रुचिरे सज्जनादरे उदरे रेणुसञ्जाते रेणुके अम्ब नमोऽस्तु ते। करुणारससम्पूर्णे नयने सुस्मितानने शोभने पाहि नो भीते रेणुके अम्ब नमोऽस्तु ते। वीरमातर्महादेवी त्वदन्या का परा भुवि तारिणी दुर्गतोऽनन्ते रेणुके अम्ब नमोऽस्तु ते। राममातर्महामाये जमदग्निप्रिया भये विजये वेदनुते रेणु के अम्ब नमोऽस्तु ते। यैरचिते तव पदे ते धन्या परमे पदे निहितास्ते सुरनुते रेणुके अम्ब नमोऽस्तु ते। न त्वदन्या गतिर्देवी परमा खलु साम्भवी भुक्तिमुक्तिप्रदेशान्ते रेणुके अम्ब नमोऽस्तु ते। यः केशवेश्वरश्चापि सृष्टिस्त्यन्तकारिणः प्रसादादेव तेनन्ते रेणुके अम्ब नमोऽस्तु ते। जगदम्बे नमोऽस्तु रेणुके परिपाहीश्वरी नः सुभावुके जय लाभयशप्रदे मुदे स्तुति रेसास्तु तवाखिलार्थदे। नावाहनं नार्चनपद्धतिं ते जाने न भक्तिं त्वयमे भवान्तके अथापि मां त्वं कुलदेवी भक्तं कुलोद्भवं पाहयपि चार्थसक्तम्। मातापुरनिवासिन्या श्रीदेव्याः स्तोत्रमुत्तमम् यः पठेत् प्रियतो भक्त्या सर्वान् कामान् स आप्नुयात्। ऐन्द्रियादिवन्दितपते वरदेऽभीष्टकामदे कामदेवरचितेनन्ते रेणुके अम्ब नमोऽस्तु ते। एकवीरे निजाधारे रुचिरे सज्जनादरे उदरे रेणुसञ्जाते रेणुके अम्ब नमोऽस्तु ते। करुणारससम्पूर्णे नयने सुस्मितानने शोभने पाहि नो भीते रेणुके अम्ब नमोऽस्तु ते। वीरमातर्महादेवी त्वदन्या का परा भुवि तारिणी दुर्गतोऽनन्ते रेणुके अम्ब नमोऽस्तु ते। राममातर्महामाये जमदग्निप्रिया भये विजये वेदनुते रेणु के अम्ब नमोऽस्तु ते। यैरचिते तव पदे ते धन्या परमे पदे निहितास्ते सुरनुते रेणुके अम्ब नमोऽस्तु ते। न त्वदन्या गतिर्देवी परमा खलु साम्भवी भुक्तिमुक्तिप्रदेशान्ते। रेणुके अम्ब नमोऽस्तु ते। यः केशवेश्वरश्चापि सृष्टिस्त्यन्तकारिणः प्रसादादेव तेनन्ते रेणुके अम्ब नमोऽस्तु ते। जगदम्बे नमोऽस्तु रेणुके परिपाहीश्वरी नः सुभावुके। जय लाभयशप्रदे मुदे स्तुति रेसास्तु तवाखिलार्थदे। नावाहनं नार्चनपद्धतिं ते जाने न भक्तिं त्वयमे भवान्तके। अथापि मां त्वं कुलदेवी भक्तं कुलोद्भवं पाहयपि चार्थसक्तं। मातापुरनिवासिन्या श्रीदेव्याः स्तोत्रमुत्तमम् यः पठेत् प्रियतो भक्त्या सर्वान् कामान् स आप्नुयात्। ऐन्द्रियादिवन्दितपते वरदेभीष्टकामदे कामदेवरचितेनन्ते रेणुके अम्ब नमोऽस्तु ते। एकवीरे निजाधारे रुचिरे सज्जनादरे उदरे रेणुसञ्जाते रेणुके अम्ब नमोऽस्तु ते। करुणारससम्पूर्णे नयने सुस्मितानने शोभने पाहि नो भीते रेणुके अम्ब नमोऽस्तु ते। वीरमातर्महादेवी त्वदन्या का परा भुवि तारिणी दुर्गतोऽनन्ते रेणुके अम्ब नमोऽस्तु ते। राममातर्महामाये जमदग्नि प्रिया भये विजये वेदनुते रेणु के अम्ब नमोऽस्तु ते। यैरचिते तव पदे ते धन्या परमे पदे निहितास्ते सुरनुते रेणुके अम्ब नमोऽस्तु ते। न त्वदन्या गतिर्देवी परमा खलु साम्भवी भुक्तिमुक्तिप्रदेशान्ते रेणुके अम्ब नमोऽस्तु ते। यः केशवेश्वरश्चापि सृष्टिस्त्यन्तकारिणः प्रसादादेव तेनन्ते रेणुके अम्ब नमोऽस्तु ते। जगदम्बे नमोऽस्तु रेणुके परिपाहीश्वरी नः सुभावुके। जय लाभयशप्रदे मुदे स्तुति रेसास्तु तवाखिलार्थदे। नावाहनं नार्चनपद्धतिं ते जाने न भक्तिं त्वयमे भवान्तके। अथापि मां त्वं कुलदेवी भक्तं कुलोद्भवं पाहयपि चार्थसक्तं। मातापुरनिवासिन्या श्रीदेव्याः स्तोत्रमुत्तमम् यः पठेत् प्रियतो भक्त्या सर्वान् कामान् स आप्नुयात्। ऐन्द्रियादिवन्दितपते वरदेभीष्टकामदे कामदेवरचितेनन्ते रेणुके अम्ब नमोऽस्तु ते। एकवीरे निजाधारे रुचिरे सज्जनादरे। उदरे रेणुसञ्जाते रेणुके अम्ब नमोऽस्तु ते। करुणारससम्पूर्णे नयने सुस्मितानने शोभने पाहि नो भीते रेणुके अम्ब नमोऽस्तु ते। वीरमातर्महादेवी त्वदन्या का परा भुवि तारिणी दुर्गतोऽनन्ते रेणुके अम्ब नमोऽस्तु ते। राममातर्महामाये जमदग्नि प्रिया भये विजये वेदनुते रेणु के अम्ब नमोऽस्तु ते। यैरर्चिते तव पदे ते धन्या परमे पदे निहितास्ते सुरनुते रेणुके अम्ब नमोऽस्तु ते। न त्वदन्या गतिर्देवी परमा खलु साम्भवी भुक्तिमुक्तिप्रदेशान्ते रेणुके अम्ब नमोऽस्तु ते। यः केशवेश्वरश्चापि सृष्टिस्त्यन्तकारिणः प्रसादादेव तेनन्ते रेणुके अम्ब नमोऽस्तु ते। जगदम्बे नमोऽस्तु रेणुके परिपाहीश्वरी नः सुभावुके जय लाभयशप्रदे मुदे स्तुति रेसास्तु तवाखिलार्थदे। नावाहनं नार्चनपद्धतिं ते जाने न भक्तिं त्वयमे भवान्तके अथापि मां त्वं कुलदेवी भक्तं कुलोद्भवं पाहयपि चार्थसक्तम्। मातापुरनिवासिन्या श्रीदेव्याः स्तोत्रमुत्तमम् यः पठेत् प्रियतो भक्त्या सर्वान् कामान् स आप्नुयात्। ऐन्द्रियादिवन्दितपते वरदेभीष्टकामदे कामदेवरचितेनन्ते रेणुके अम्ब नमोऽस्तु ते। एकवीरे निजाधारे रुचिरे सज्जनादरे उदरे रेणुसञ्जाते रेणुके अम्ब नमोऽस्तु ते। करुणारससम्पूर्णे नयने सुस्मितानने शोभने पाहि नो भीते रेणुके अम्ब नमोऽस्तु ते। वीरमातर्महादेवी त्वदन्या का परा भुवि तारिणी दुर्गतोऽनन्ते रेणुके अम्ब नमोऽस्तु ते। राममातर्महामाये जमदग्नि प्रिया भये विजये वेदनुते रेणु के अम्ब नमोऽस्तु ते। यैरर्चिते तव पदे ते धन्या परमे पदे निहितास्ते सुरनुते रेणुके अम्ब नमोऽस्तु ते। न त्वदन्या गतिर्देवी परमा खलु साम्भवी भुक्तिमुक्तिप्रदेशान्ते रेणुके अम्ब नमोऽस्तु ते। यः केशवेश्वरश्चापि सृष्टिस्त्यन्तकारिणः प्रसादादेव तेनन्ते रेणुके अम्ब नमोऽस्तु ते। जगदम्बे नमोऽस्तु रेणुके परिपाहीश्वरी नः सुभावुके। जय लाभ यश प्रदे मुदे स्तुति रेसास्तु तवाखिलार्थदे। नावाहनं नार्चनपद्धतिं ते जाने न भक्तिं त्वयमे भवान्तके। अथापि मां त्वं कुलदेवी भक्तं कुलोद्भवं पाहयपि चार्थसक्तं। मातापुरनिवासिन्या श्रीदेव्याः स्तोत्रमुत्तमम् यः पठेत् प्रियतो भक्त्या सर्वान् कामान् स आप्नुयात्। ऐन्द्रियादिवन्दितपते वरदेभीष्टकामदे कामदेवरचितेनन्ते रेणुके अम्ब नमोऽस्तु ते। एकवीरे निजाधारे रुचिरे सज्जनादरे उदरे रेणुसञ्जाते रेणुके अम्ब नमोऽस्तु ते। करुणारससम्पूर्णे नयने सुस्मितानने शोभने पाहि नो भीते रेणुके अम्ब नमोऽस्तु ते। वीरमातर्महादेवी त्वदन्या का परा भुवि तारणे दुर्गतोऽनन्ते रेणुके अम्ब नमोऽस्तु ते। राममातर्महामाये जमदग्नि प्रिया भये विजये वेदनुते रेणु के अम्ब नमोऽस्तु ते। यैरचिते तव पदे ते धन्या परमे पदे निहितास्ते सुरनुते रेणुके अम्ब नमोऽस्तु ते। न त्वदन्या गतिर्देवी परमा खलु साम्भवी भुक्तिमुक्तिप्रदेशान्ते रेणुके अम्ब नमोऽस्तु ते। यः केशवेश्वरश्चापि सृष्टिस्त्यन्तकारिणः प्रसादादेवतेनन्ते रेणुके अम्ब नमोऽस्तु ते। जगदम्बे नमोऽस्तु रेणुके परिपाहीश्वरी नः सुभावुके। जय लाभ यश प्रदे मुदे स्तुति रेसास्तु तवाखिलार्थदे। नावाहनं नार्चनपद्धतिं ते जाने न भक्तिं त्वयमे भवान्तके। अथापि मां त्वं कुलदेवी भक्तं कुलोद्भवं पाहयपि चार्थसक्तं। मातापुरनिवासिन्या श्रीदेव्याः स्तोत्रमुत्तमम् यः पठेत् प्रियतो भक्त्या सर्वान् कामान् स आप्नुयात्। ऐन्द्रियादिवन्दितपते वरदेभीष्टकामदे कामदेवरचितेनन्ते रेणुके अम्ब नमोऽस्तु ते। एकवीरे निजाधारे रुचिरे सज्जनादरे उदरे रेणुसञ्जाते रेणुके अम्ब नमोऽस्तु ते। करुणारससम्पूर्णे नयने सुस्मितानने शोभने। शोभने पाहि नो भीते रेणुके अम्ब नमोऽस्तु ते। वीरमातर्महादेवी त्वदन्या का परा भुवि तारणे दुर्गतोऽनन्ते रेणुके अम्ब नमोऽस्तु ते। राममातर्महामाये जमदग्नि प्रिया भये विजये वेदनुते रेणु के अम्ब नमोऽस्तु ते। यैरचिते तव पदे ते धन्या परमे पदे निहितास्ते शूरनुते रेणुके अम्ब नमोऽस्तु ते। न त्वदन्या गतिर्देवी परमा खलु साम्भवी भुक्तिमुक्तिप्रदेशान्ते रेणुके अम्ब नमोऽस्तु ते। यः केशवेश्वरश्चापि सृष्टिस्त्यन्तकारिणः प्रसादादेव तेनन्ते रेणुके अम्ब नमोऽस्तु ते। जगदम्बे नमोऽस्तु रेणुके परिपाहीश्वरी नः सुभावुके जय लाभ यश प्रदे मुदे स्तुति रेसास्तु तवाखिलार्थदे। नावाहनं नार्चनपद्धतिं ते जाने न भक्तिं त्वयमे भवान्तके अथापि मां त्वं कुलदेवी भक्तं कुलोद्भवं पाहयपि चार्थसक्तम्। मातापुरनिवासिन्या श्रीदेव्याः स्तोत्रमुत्तमम् यः पठेत् प्रियतो भक्त्या सर्वान् कामान् स आप्नुयात्। ऐन्द्रियादिवन्दितपते वरदेभीष्टकामदे कामदेवरचितेनन्ते रेणुके अम्ब नमोऽस्तु ते। एकवीरे निजाधारे रुचिरे सज्जनादरे उदरे रेणुसञ्जाते रेणुके अम्ब नमोऽस्तु ते। करुणारससम्पूर्णे नयने सुस्मितानने शोभने पाहि नो भीते रेणुके अम्ब नमोऽस्तु ते। वीरमातर्महादेवी त्वदन्या का परा भुवि तारणे दुर्गतोऽनन्ते रेणुके अम्ब नमोऽस्तु ते। राममातर्महामाये जमदग्नि प्रिया भये विजये वेदनुते रेणु के अम्ब नमोऽस्तु ते। यैरचिते तव पदे ते धन्या परमे पदे निहितास्ते शूरनुते रेणुके अम्ब नमोऽस्तु ते। न त्वदन्या गतिर्देवी परमा खलु साम्भवी भुक्तिमुक्तिप्रदेशान्ते रेणुके अम्ब नमोऽस्तु ते। यः केशवेश्वरश्चापि सृष्टिस्त्यन्तकारिणः प्रसादादेव तेनन्ते रेणुके अम्ब नमोऽस्तु ते। जगदम्बे नमोऽस्तु रेणुके परिपाहीश्वरी नः सुभावुके जय लाभ यश प्रदे मुदे स्तुति। रेसास्तु तवाखिलार्थदे। नावाहनं नार्चनपद्धतिं ते जाने न भक्तिं त्वयमे भवान्तके। अथापि मां त्वं कुलदेवि भक्तं कुलोद्भवं पाहयपि चार्थसक्तम्। मातापुरनिवासिन्या श्रीदेव्याः स्तोत्रमुत्तमम् यः पठेत् प्रियतो भक्त्या सर्वान् कामान् स आप्नुयात्। श्री वासुदेवानंद सरस्वती पंडित विरचितं श्री रेणुका स्तोत्रम्। श्री सरस्वत्यार्पणमस्तु। ॐ श्री सरस्वत्यै नमः।